नमस्कार। अहो संस्कृत समुपासका सर्वेभ्यः नमो नमः। अद्य संस्कृत सप्ताहमभिलक्ष्य अहं भवतां समक्षे संस्कृत विषये किमपि वक्तुम् इच्छामि। संस्कृत भारतदेशस्य आत्मा अस्ति। इयं भाषा न केवलं देववाणी अपितु समेषां भारतीयभाषाणां जननी अस्ति। भारतीय ज्ञान विज्ञान परंपरायाः एषा भाषा एव मुख्यं साधनम् अस्ति। वयं भारतीय जनाः अस्मः एतस्य प्रमाणम् एषा एव भाषा यच्छति। न केवलं भारतीयाः अपितु अन्ये वैदेशिकाः विद्वांसः अपि सम्प्रति मन्यन्ते यत् एषा भाषा एका श्रेष्ठा भाषा, सरला भाषा, मधुरा भाषा, वैज्ञानिकी भाषा च अस्ति। एतस्याः भाषायाः विशेषतायाः विषये वयम् अधिकं किं वदामः? तत्र यत् किमपि वयं वदामः तत् सर्वं वाक्यं न्यूनमेव भविष्यति। यतोहि एतस्याः भाषायाः विशेषता इतोपि अधिका अस्ति। पारंपरिकदृष्ट्या यदि वयं पश्यामः तर्हि यदा भारतदेशे संस्कृतभाषा प्रचलिता आसीत् तस्मिन् काले अयं देशः विश्वगुरु पदे विराजमानः आसीत्। यदा गुरुकुलानां ह्रासः जातः, छात्राः संस्कृत अध्ययने स्व नैराश्य भावं प्रदर्शितवन्तः, ततः एव भारतदेशस्य संपन्नतायां उपरि
प्रश्नचिह्नः आगतः। भवन्तः जानन्ति यत् एषा भाषा कीदृशी अस्ति, एतस्य व्याकरणं कीदृशम् अस्ति, एतस्याः भाषायाः साहित्यं कीदृशम् अस्ति। सर्वप्रथमं भाषाविषये वयं वदामः। भाषा कीदृशी अस्ति। संस्कृतभाषा तादृशी भाषा अस्ति यां भाषां श्रुत्वा ये अशिक्षिताः निरक्षर जनाः भवन्ति, ते अपि एनां भाषां श्रुत्वा शनैः शनैः एतस्याः भाषायाः भावम् अवगन्तुं शक्नुवन्ति। एषा भाषा तादृशी भाषा अस्ति यया भाषया भारतदेशे अस्माकं षोडश संस्काराणां पद्धतिं अनुसृत्य जनाः तेषु संस्कारेषु प्रवृत्ताः भवन्ति। एतस्याः भाषायाः व्याकरणसन्दर्भे तत्र महावैयाकरणभर्तृहरिणा उक्तम् अस्ति, इदमाद्यं पदस्थानं सिद्धिसोपानपर्मणाम् इयं सा मोक्षमानानाम् अजिह्मा राजपद्धति। अर्थात संस्कृत व्याकरणस्य स्थानं श्रेष्ठस्थानम् अस्ति। एषः मार्गः राजमार्गः अस्ति। व्याकरणस्य मार्गः, संस्कृत व्याकरणस्य मार्गः राजमार्गः। मोक्षमानानाम् अर्थात मुमुक्षूणां ये केचन येषां केषाञ्चन तत्र मोक्षे इच्छा अस्ति। अस्माकं मूलभूतलक्ष्यं किम् अस्ति? पृथिव्यां मोक्षप्राप्तिः। तो ये केचन मोक्षप्राप्तकर्तारः सन्ति, तेषां समेषां कृते एतत् व्याकरणं, संस्कृतव्याकरणं राजमार्गः अस्ति। अत्र यदि वयम् आधुनिकसन्दर्भे एतस्याः भाषायाः प्रासङ्गिकता विषये वयं पश्यामः, तर्हि तत्रापि अस्माकं यद् आधुनिकसङ्गणकविषयः अस्ति, तत्रापि सङ्गणकशास्त्रे अपि संस्कृतस्य प्रासङ्गिकता दृश्यते। या अस्माकं मल्टीलिङ्ग्वा पद्धति सिस्टम् अस्ति, बहुभाषी पद्धति अस्ति, तत्र अपि संस्कृतभाषायाः उपयोगिता अस्माभिः दृश्यते। व्याकरणे तत्र संस्कृतभाषायां वाक्यनिर्माणे यदा वयं पश्यामः यद् रामः पुस्तकं पठति इत्यस्य वाक्यस्य स्थाने यदि वयं पुस्तकं रामः पठति अथवा पठति पुस्तकं रामः, अत्र एतेषु त्रिषु वाक्येषु सर्वाणि वाक्यानि शुद्धानि सन्ति। एतत् अन्यत्र अन्यासु भाषासु एषा व्यवस्था अस्माभिः न दृश्यते।
सम्प्रति भारते संस्कृतविषयं प्रति, संस्कृतभाषां प्रति, संस्कृतसाहित्यं प्रति पुनः जागरणं दृश्यते। न केवलं भारतीयाः अपि तु वैदेशिकाः अपि एनां भाषां वदन्ति। सर्वत्र एतस्याः भाषायाः प्रचारप्रसारः दृश्यते। संस्कृतसप्ताहस्य अस्माकम् एकमेव लक्ष्यं भवति यत् सर्वत्र वातावरणं संस्कृतमय वातावरणं सर्वत्र भवेत्। जनाः संस्कृतवाक्यानाम् उच्चारणं कुर्युः। छात्रेषु अपि संस्कृतविषयं प्रति रुचिजागरणं भवेत्। संस्कृतश्लोकमाध्यमेन, संस्कृतगीतमाध्यमेन, संस्कृतनाटकमाध्यमेन अपि तु अन्यैः विविधैः साधनैः वयं संस्कृतस्य प्रचाराय प्रयत्नं कुर्मः। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः।